नमस्ते मित्रमैत्रीनो तत् ऐक श्र स्वामी विरचित रेणुकास्तोत्र सुरवात् कुया शिवां शान्तरूपां मणोवागतीतां निजानन्दपूर्णां सदाद्वैतरूपां परां वेतकम्यां परब्रह्मरूपां भजे रेणुकां सर्वलोकैकवेद्या सदाचारसद्भक्तिबोधादिभीर्या गुरोरङ्घ्रिशुश्रूषया मुख्यवृत्त्या सुवेद्या सुलभ्या परानन्दपूर्णा भजे रेणुकां तां विमोह प्रशान्त्यै श्रुतिर्नेति नेतीति नेती सर्वं निरस्य वदत्येकमाद्यं विभुं चित् सुखं यत् तदेवावशिष्टं स्वरूपं विशुद्धम् भजे रेणुकां तां सदा मृत्युहीनाम् यदानन्दसिन्धौ निमग्नो न पश्यद् अहोकर्मजालं फलं वा न जैवं न शैवं जगन्नैव मायां चिदेकस्वरूपां भजे रेणुकान्ताम् अनेकान्तिकां सर्वभेदातिरूपां तमोज्ञानदुःखातिकां शुद्धरूपां सधात्मविद्याप्रदानैकशिलाम् भजे रेणुकामुक्तिसौख्याधिदेवीम् त्रितापप्रशान्त्यै समाराध्यमाणां सदा जीवलोके स्वसौख्यप्रदात्रीं भवाम्भोदिसेतुं चिदानन्दकन्दां भजे रेणुकाज्ञानमुद्रैकलक्षा सदा भक्तरत्कौमुदीं भद्रभद्रां सदोकारवाचां चरेण्यां शरण्यां स्वभक्ततिनाशां शुभाङ्गां गुणाढ्यां भजे रेणुकां भक्त्यसौख्याप्तिरूपा सदा भक्तवात्सल्यपूर्णां सुरम्यां सुरेन्द्रादिभिः स्तूयमाणां सुसूक्तैः सदा भक्तवृन्दैश्च संसेव्यमानां भजे रेणुकां भक्तभाग्याम्भवाणी पठेद्यो सदा भक्तियक्तो विशुद्धः स्ववर्णाश्रमाचारतो नित्ययुक्तः सदामुक् कृति रेणुकाया प्रसादात् सदा राजते राजते लोकपुज्य इति श्रीमत् परमहंसपरिव्राजकाचार्य सद्गुरुभगवता श्रीधरस्वामिना विरचितं श्रीणुकास्तोत्रं सम्पूर्णं धन्यवादः